Sevadena Aham Sarvada Sakala Bhavishya. Srino Mi Yat Lakshmana Atiya Supurusha Asti Aho Dirthaya Nasika Gauram Cha Varnam Kim Kupalam Tasya Mamsam Asti. Kintu Etataha Kim Chintanam Sattu Mama Pati Deva Bhavishya Aham Adhunaiva Bhavishyami Tasya Nikate Kintu Tat Purve Kinchit Satyam Karishyami.
Lakshmana by Bhavya Sharma, Sita Shubhayon Das, Ravana Liana Mukherjee, and Surpanakha Puravshi Ajayjur. Hari Shirathoja Hari Shirathoja.
Nay, Matkula Shankara. They are all afraid of bed bugs. So, Kamala Kamale Shete. Rashete Himale. Shirathauja Karishete. Nay, Matkula Shankara. Arjuna bina
अन्यत् कमपि विवाहं न करिष्यामि। जानामि पुत्री, जानामि त्वम् अर्जुना विवाहं कर्तुम् इच्छसि। किन्तु किन्तु पाण्डवा किं जीविता सन्ति? एतदेव जटिलं प्रश्नम् अस्ति। अन्यत् अनेके नेता राजपुत्रा च तेषां परिचयपत्राणि प्रेषयन्ति स्म। त्वां विवाहं कर्तुम् आग्रहं प्रकाशं कुर्वन्ति के? अहम् एतं सर्वं ज्ञातुं न इच्छामि। अहं तु अर्जुनायामेव मर्यादानं करिष्यामि। चिन्तया प्रयोजनं नास्ति। अर्जुनप्रिया, कोऽपि पाञ्चाल्या पाणिग्रहणं न करिष्यति। एतदेव भाग्यस्य विधानम्। धन्य अहं गोविन्द, भवतः वचनम् अतीव सुललितम्। परन्तु एतत् कथं सम्भविष्यति भगवन्? महाभारत पाचिकोणे इति कारणस्य सहायतया वयं पाञ्चाल्ये शाला मनवा च स्वयंवरसभा आयोजनं करिष्यामि। तत्रैका प्रतियोगिता भविष्यति। प्रत्येकपाणिप्रार्थी स्वगुणं तत्र दर्शयिष्यति। यादृशेन गुणेन दर्शकाः स्तम्भिताः वाक्यहताः च स्थास्यन्ति। श्रेष्ठ स्वरूपं तस्य पत्नी
कि भगवान प्रस्तुत आमाय अहम द्रौपद्या हृदय जेष्यामि काव्य रसेन काव्य रचनाया काव्य पाठे च अहम अतीव पटु अस्मि अधुना स्वरचितं सुललितं काव्य पाठं च करोमि कश्चित् कांता विरह गुरुणा स्वाधिकार प्रमत्तः शापे नास्तं गमितं महिमा हे भगवन् प्रतिदिनं काव्यश्रवणेन समय भविष्यति किं कथं पश्यामि दूरदर्शने धारावाहिकानि चित्राणि
की पुत्री का महिम पति वर्जित सत्य कथम अक्षय श्रेष्ठ है का भविष्यति मम कन्याया पति शिशुपाल भवान बहिष्कृत अहो प्राप्त वयस्क महिला मार्टी उत्तेजनाया फिरती मम अतीव सौभाग्यम ममीतां विवाहं न करिष्यामि कति निर्बोधा वशिष्ठा परमर्ति प्रतियोगी Thank you.
तस्य स्मश्रुयुक्ते आनने किं अहं न पश्यामि अर्जुनस्य बुद्धिदीप्ते नयने सः बाहुद्वय किं स न कश्यचित् योधिवीरस्य बाहुद्वय सः एव मम प्रियतमः अहं तु निश्चिता अस्मि तं मञ्चे आह्वानं करोतु
Thank you.